जयतु जयतु सूर्यं सप्तलोकैकदीपम् किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणनिगमगम्यं शादिमादित्यमूर्तिम् सकलभुवनवन्द्यं भास्करं तं नमामि ततो युद्धपरिश्रान्तं समरे चिन्तया रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् <laughs> दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो गुह्यं सनातनं येन सर्वा नरीन्वल्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे क्षय्यं परमं शुभम् सर्वमङ्गलमाङ्कल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः प्रजापतिः महेन्द्रोदनदकालो यम सोमोह्यपापदिः पितरो वसवसाध्या हृस्विनो मरुतो मनुः वायुवन्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य गगपूषागभस्तिमान् सुवर्णसदृशो भो हरिदश्व सहस्राचि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनशम्भु त्वष्टा मार्ताण्ड अंशुमा हिरण्यगर्भशिशिर तवनो भास्करोर्विः अग्निगर्भोदिते पुत्र शङ्खशिशिरनाशनः ोमनाथस्तमो भेदी ऋग्यजो सामपारगः घनवृष्टिरपामित्रो आतपी आतपीमण्टली मृत्यु पिङ्कल सर्वतापनः कविर्विश्वो महातेज रिक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहसांशु आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वभुषे नमः तमोग्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतज्ञाय देवाय ज्योतिषां पतये नमः तक्त वन्नये विश्वकर्मणि नमस्तमोऽभिनिज्ञाय रुजये लोगसाक्षिणी नाशयत्येष वैभूतं तदेवस्य जति प्रभुः पायत्येष तपत्येष वर्षतेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठिदः केष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्विप्रभुः येन मापत्सु कृच्छ्रेषु कान्दारेषु भयेषु च कीर्तयन् पुरुष देवदेवं जिगल्पतिम् एतत् त्रिकुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो च यदागतम् एतत् श्रुत्वा महाते च नष्टशोको धारयामास सुप्रीदो राघव प्रयदात्मवा आदित्यं प्रेक्ष्य जिप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्यशुजिर्भुक्त्वा धनुराताय वीर्यवा रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुभागमत सर्वयत्नेन महदा वधि तस्य धृतो भवत् अधरविरवतन्निरीक्ष्य रामं मुदितमना परमं प्रक्षुष्यमाणः निशिचरपदि सं क्षयं विदित्वा सुरगणमध्य भजस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयम् लोकैगचित्तं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्म शिवस्वरूपहृदयं वन्दे सताभास्करं। भानो भास्करमार्ताण्डचण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देही न भोस्तु ते अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रिक्ष ऋक्षमहाप्रभो इति श्रीमद्वात्मीकी रामायणे युद्धकाण्डे पञ्चोत्तरशततमसर्गात्मकम् आदित्यहृदयस्तोत्रं समाप्तम्